अस्तु, धन्यवादः। किञ्चित् वयं चर्चां कुर्मः, किञ्चित् वयं पठामः। सर्वप्रथमं भवताम् उपस्थितिः भवेत्। उपस्थितिं स्वीकरोमि एकवारम्। अनुक्रमाङ्कं वदन्तु भवन्तः। 28 तः 54 पर्यन्तं भवन्तः तत् अत्र संख्या अस्ति। अस्तु, पूर्वं 28 भवन्तः त्यजन्तु। यदि न किमस्ति कि भवतां कक्षा अस्ति। 28 तः 54 पर्यन्तम् अस्ति। भवन्तः यदि 28 से लेकर 54 तक के लिए कक्षा है ये वाली, बाकी के इससे पहले या इससे बाद के जा सकते हैं छात्र। ठीक है। हाँ, 28 नास्ति। 29 30 31 32 33 34 35 36 नास्ति। 37 38 39 नास्ति। 40 अस्ति। 41 42 43 चतुश्चत्वारिंशत् 45 अस्मि आचार्यः। 46 उपस्थिता अस्मि। 48 उपस्थितोऽस्मि। 49 नास्ति। 50 आं महोदय अस्मि। 51 अस्मि महोदय। 52 आं महोदय। 53 नास्ति। उपस्थितोऽस्मि महोदय। अस्ति। 54 उपस्थितोऽस्मि महोदय। आम् आम् अस्तु। 54 54 नास्ति। पंचषड् छात्राः न सन्ति। अस्तु, तर्हि पुनः भवतां समेषाम् एकवारम् अस्माकं कक्षायां स्वागतम्। अद्य वयं किञ्चित् पठामः। सर्वेभ्यः नमः। स्क्रीन् सम्भवतः भवतां कृते दृश्यते इति अहं चिन्तयामि। दृश्यते स्क्रीन्? आम्, अस्तु। हाँ, किञ्चित् वयं अत्र पश्यन्तु एकवारं। यथा लघुबालकः भवति, लघुबालकः शिशु, सः यथा बाल्यकाले भवति, बाल्यकालः तत्र शिशुकालः, शिशु भवति, सः चलितुं न जानाति, किन्तु किं करोति सः जानोपरि तत्र चलति, तत्र घुटनोपरि एवं कुडनना इति तत्र करोति। तथं तत्र प्रयासं करोति, बहुवारं प्रयासं करोति, तस्य त्रुटिः भवति, सः किं पतति, तथापि सः वारं वारं प्रयासं करोति। यदा तस्य प्रभावः, तस्य प्रयासः सम्पूर्णः भवति, कि वारं वारं तत् रोदनमपि करोति, तथापि सः अहं तु चलितुं प्रयासं करोमि। अनन्तरं सः चिन्तयति अहं कथं न चलितुं शक्नोमि। सः आसन्दं स्वीकरोति, यथा आसन्दः भवति, भित्तिः भवति, तो भित्तिः उपरि तत्र आधारः स्वीकरोति। अनन्तरं तत्र किं करोति, सः अग्रे चलति, प्रयासं करोति। अनन्तरं तस्य त्रुटिः भवति,
कि एकवारं सः चलति, अनन्तरं सः पतति, पुनः चलति, पुनः पतति। इतोपि तत्र द्वितीयं किं भवति, यथा भवन्तः यदि कार्टून् पश्यन्ति चेत् तत्र किं भवति, मोटु पतलु इति कार्टून् आगच्छति, तत्र भवन्तः सम्भवतः दृष्टवन्तः स्युः इति। तु किं भवति, तत्र यथा मोटु भवति तस्य किं, यदा उदरं भवति, उदरम् अस्ति न अस्माकं, तो उदरं रिक्तं भवति, तर्हि तस्य मनः न लगति। सः वदति, पतलु महोदय, यदा मम उदरं रिक्तं भवति तदा मम मस्तिष्कः कार्यं न करोति। अनन्तरं सः तत्र बहु चिन्तनं करोति, अनन्तरं तस्य किं भवति, एकं तत्र उद्दीपकः इति भवति। अत्र पश्यन्तु एकवारं, थाण्डैक् महोदयस्य सिद्धान्तः, उद्दीपक अनुक्रिया सिद्धान्तः। भवन्तः पुनः तत्र एकवारं पठितवन्तः स्युः, तथापि एकवारं पुनः तस्य अभ्यासः इतोपि भविष्यति। यथा उद्दीपक अनुक्रिया नाम्ना एव ज्ञायते, यथा अस्माकं कृते बुभुक्षा भवति, बुभुक्षा किमस्ति, उद्दीपन, उद्दीपनं किं भवति, वातावरणं, यथा अस्माकं तद् वातावरणानुसारम् उद्दीपनं भवति। यथा बुभुक्षा, तो बुभुक्षा वयम् अस्माकं सामान्य सर्वेषां कृते बुभुक्षा भवति। अनन्तरं किं भवति, कि बुभुक्षा यदा भवति तत्र अस्माकं पुरतः यदा भोजनं भवति, तो भोजनं भवति किम्, अस्माकं मुखे जलम् आगच्छति, तो मम तत्र मम कृते बहु बुभुक्षा अस्ति, अहं किं करोमि, भोजनं करोमि, तो भोजनं भवति उद्दीपकः, तो भोजनं किं भवति, उद्दीपकः। अनन्तरं यत् बुभुक्षा अस्ति, तो बुभुक्षा अस्ति उद्दीपनं। यथा इतोपि एकम् उदाहरणं पश्यन्तु, यथा परीक्षा भवति, वयं परीक्षां दद्मः, तत्र किं भवति कि यदा परीक्षा समीपम् आगच्छति तस्मिन् समये वयं यदि अध्ययनं न कुर्मः चेत् परीक्षा अध्ययनं, 10वीं कक्षायां 9वीं कक्षायां परीक्षा अध्ययनं पुस्तकम् आगच्छति, तत्र वयं पठामः, अरे पुस्तकम् अस्ति, बहुवारं पठामः, तत्र किं भवति, उद्दीपक अस्ति, तत्र वयं गच्छामः तत्र पठितुं। यदि अहं सम्यक् पठामि चेत् तत्र किं भविष्यति, सफलः, तत्र परिणामः सम्यक् इति आगच्छति। तथैव अस्माकं सिद्धान्तः अस्ति, अस्य उद्दीपक अनुक्रिया सिद्धान्तस्य अन्य नामानि अपि सन्ति, यथा संबंध सिद्धान्तः, संयोजनवादः, प्रयत्न त्रुटि सिद्धान्तः। तत्र आङ्ग्लमाध्यमेन अपि तत्र कथ्यते, यथा प्रयत्न त्रुटि सिद्धान्तः कथं भवति, थ्योरी ऑफ ट्रायल एंड एरर इति आङ्ग्लभाषायाम् अपि तत्र अस्य नाम अस्ति। अनन्तरं पश्यन्तु एकवारं, यथा थोण्डैक् महोदयस्य परिचयं वयम् एकवारं स्वीकुर्मः, कि भई थोण्डैक् महोदय कुतः आसीत्, कस्य देशतः, तो अमेरिका देशीयः, थोण्डैक् महोदयः अमेरिका देशतः आसीत्, अमेरिका देशीयः मनोवैज्ञानिकः, बहु तत्र रिसर्च बहु शोधं कृतवान्। महोदयस्य सम्पूर्णं नाम आसीत् एडवर्ड ली थोण्डैक्। कदाचित् परीक्षायाम् अपि आगच्छति, B.Ed कक्षायां, शिक्षाशास्त्री कक्षायां तो न पृच्छति, किन्तु यदा वयं तत्र कथं तत् परीक्षा भवति, यथा M.Ed कृते वयं परीक्षां दद्मः, यथा भवन्तः B.Ed कुर्वन्ति, यदि अग्रिमवर्षे यदि अथवा B.Ed अनन्तरं शिक्षाशास्त्री अनन्तरं यदा शिक्षाचार्यं करिष्यन्ति चेत् एतादृशप्रश्नाः आगच्छन्ति। थोण्डैक् महोदयस्य सम्पूर्णनाम किम् अस्ति, तत्र क्षम्यतां, तत्र देशतः महोदय, तत्र थोण्डैक् महोदयस्य देशः कः आसीत्, अनन्तरं महोदयस्य ग्रन्थस्य नाम किम् अस्ति, एनिमल इंटेलिजेंस। अस्मिन् ग्रन्थे एव अयं तत् सिद्धान्तः अस्ति, एषः सिद्धान्तः अस्ति, किम्, एनिमल इंटेलिजेंस पुस्तक अस्ति, ग्रन्थः अस्ति एडवर्ड ली थोण्डैक् महोदयस्य। तो किम् प्रयत्न त्रुटि सिद्धान्तः तस्य नाम्नः एव ज्ञायते। अनन्तरं भवन्तः पश्यन्तु, उद्दीपन अनुक्रिया, स्टिम्युलस अनुक्रिया किं भवति, रिस्पांस इति भवति। यथा प्रथमा पंक्ति अस्ति कि जनः कमपि विषयं प्रयत्नस्य त्रुटेश्च आधारे अधिगच्छति। कः अर्थः, तत्र किं भवति, यदा कोऽपि जनः भवति, तो जनः केन माध्यमेन तत्र बहुवारं प्रयत्नं करोति। यथा अहं पूर्वमपि तस्य उदाहरणत्रयं दत्तवान्, 3 उदाहरणं दिए, तो ततः एव किं भवति कि जनः यदा प्रयत्नम् एव न करोति, यदि अहं यथा
लेखनी अस्ति अहं लिखामि। यदि अहं लेखितुं प्रयासम् एव न करिष्यामि चेत् त्रुटि न भविष्यति। यदि त्रुटि एव न भविष्यति चेत् अहं कथम् अवगच्छामि कि अहं लेखितुं जानामि, अहं लेखितुम् एव न शक्नोमि। अस्माकं वारं वारं त्रुटि भवति। इतोपि सामान्य उदाहरणं, लघु उदाहरणं पश्यन्तु। यथा संस्कृतसम्भाषणं, सरल संस्कृतसम्भाषणं भवति। अनेके विद्वांसः भवन्ति, वैयाकरणाः भवन्ति, किन्तु तत्र प्राक्शास्त्रीतः 11वीतः PhD पर्यन्तम् अपि पठन्ति, किन्तु सम्भाषणं वक्तुं न शक्नुवन्ति, तत्र प्रयासं न करोति। तेषां किं चिन्तनं, त्रुटि अहं न करोमि। यदि त्रुटि न भवति चेत् तस्य लाभः एव न भवति। यथा भवन्तः जानन्ति, बल्ब इति तत्र विद्युत् दीपः भवति। एतस्य आविष्कारकः एकः तत्र आसीत् महोदय। सः 100 वारं प्रयासं कृतवान्, 99 वारं सः असफलः। 99 वारं महोदयः असफलः जातः। अनन्तरं तस्य बहु त्रुटियः, तत् कति 99 त्रुटयः जाताः। अनन्तरं 100 वारं सः लक्ष्यं तत्र प्राप्नोति, परिणामं तत्र सफलतां प्राप्नोति। अतः अस्माकं किं भवति कि जनः कमपि विषयं कमपि भवेत्, लेखनं, पठनं, हसनं, भोजननिर्माणं, यदि वयं किं कुर्मः, प्रारम्भे रोटिका बेलनं कुर्मः, तो रोटिका बेलन समये एकस्मिन् दिने भारतस्य नक्शा निर्माणं भवति, एकस्मिन् दिने चीन देशस्य निर्माणं भवति, मध्यप्रदेशस्य ओडिशा प्रदेशस्य तत्र निर्माणं भवति न भवति। अनेके छात्राः रोटिका बेलनं कुर्वन्ति। अधुना तु बालकाः अपि कुर्वन्ति, किं तत्र बहिः जनाः तत्र निवासं कुर्वन्ति प्रकोष्ठं स्वीकृत्य। अतः किं भवति कि तत्र बहुवारं प्रयासं करोति, किं त्रुटिः भवति, त्रुटि अनन्तरं तस्य परिणामः सम्यक् भवति। देखो, प्रारम्भे त्रुटीनां बाहुल्यं भवति एव। प्रारम्भे किं भवति, बहवः तत्र त्रुटयः भवन्ति। कि वयम् एकं कार्यं यथा ABCD, यदि बालकः ABCD इति लिखति चेत् प्रारम्भे एतादृशम् ए गच्छति, एवं बड़ा चौड़ा लम्बा चौड़ा, तत् अट्कन् चट्कन् मट्कन् लट्कन् सर्वं तत्र स्थापयति। अनन्तरं सः यदा हस्तं स्वीकरोति, वारं वारं लिखति, A लिखति, B लिखति, C लिखति, वारं वारं प्रयासं करोति चेत् तस्य त्रुटि सम्यक् भवति। अनन्तरं पश्यन्तु, अरे कुत्र गच्छ, क्षम्यताम्, एकं निमेष, ध्वनि आगच्छति, लेफ्ट तो नहीं हो गया कक्षा से? किं भवति कि नेटवर्क समस्या अपि कदाचित् भवति। यथा कक्षातः साक्षात् बहिः आगच्छामि चेत् समस्या भवति, अरे छात्राः तु सन्ति किन्तु अहं कक्षायां नास्मि, एतादृशः तत्र प्रयोगः भवति। न समझ में तो आगच्छति, अहं किं वदामि, भवन्तः अवगच्छन्ति? एतादृशः न भवेत् कि एषः किं वदति न जाने, बहु भाषणं करोति, एतादृश एवं किमपि नास्ति। यदि भवन्तः सम्यक् अवगच्छन्ति चेत् समीचीनं। मम कथनस्य तात्पर्यं तदेव अस्ति, भवन्तः तत्र अवगच्छन्तु। यदि परीक्षायाम् एतादृशी स्थितिः भवति कि भवन्तं तत्र प्रश्नपत्रे लेखनीयं भवति चेत् भवन्तः लेखितुम् अपि समर्थाः भवेयुः। अनन्तरम् अवगच्छन्तु अपि। पूर्वं तु किं, यदि वयं सम्यक्तया अवगच्छामः, प्रयोगं तत्र अवगच्छामः, कुर्मः न, प्रयोगं तु वयं न कुर्मः। यदि कोऽपि तादृशः भवति चेत् वयं प्रयोगमपि अग्रे पश्यामः। यथा तृतीयः तत्र बिन्दुः अस्ति, अभ्यासमाध्यमेन त्रुटयः न्यूनाः भवन्ति। यथा द्वितीयः बिन्दुः आसीत्, अनन्तरं तृतीयः सामान्यं, यथा प्रारम्भे त्रुटीनां बाहुल्यं भवति, अनन्तरम् अभ्यासमाध्यमेन यदि वयं वारं वारम् अभ्यासं कुर्मः। एकं हिंदी दोहा अस्ति, कहा जानाति कि करत करत अभ्यास के जड़मति होत सुजान, सिल पर पड़त निशान। तो किं भवति कि इतः एव कि अस्मासु तद् ग्रन्थेषु बहु किमपि वर्तते कि वयम् अध्ययनं न कुर्मः अथवा अध्ययनं कुर्मः तथापि वयं चिन्तनं कुर्मः, ओहो एतत् उदाहरणं कुत्र अस्ति, उदाहरणं कुत्र लभ्यते, वयं वारं वारं चिन्तनं तथा कर्तुं न शक्नुमः। किन्तु तत्र अस्माकं हिन्दी भाषायां, संस्कृतभाषायां बहु किमपि तत्र अस्ति। वयम् अभ्यासं कुर्मः, तो अभ्यासमाध्यमेन किं भवति, त्रुटयः न्यूनाः भवन्ति, अस्माकं रोटिका अपि सम्यक् भवति। यदि आप किं भवति, भवन्तः एक वर्ष पूर्वं यदि मम रोटिका पश्यन्ति चेत् तत् आडी टाडी कैसी लेटी मेटी सर्वं निर्माणं भवति, किन्तु अधुना पश्यन्ति चेत् बहु सम्यक् रोटिका निर्माणं भवति। यत् भाषा अपि शुद्धा भवति। यदि वयं वारं वारम् अभ्यासं कुर्मः,
एतत् संस्कृतसम्भाषणमस्ति। यथा अहम् अधुना संस्कृतमाध्यमेन वदामि, तो भवन्तः न वदन्ति चेत् कथं? तत्र वारं वारं यदि भवन्तः अभ्यासं करिष्यन्ति चेत् तत्र त्रुटयः भवन्ति, तो त्रुटयः दूरी तत्र अभ्यासमाध्यमेन गच्छति। त्रुटि विना अपि अनन्तरं कार्यं भवति। स्वाभाविकमस्ति कि वयं वारं वारम् अभ्यासं कुर्मः, तो एकस्मिन् क्षणे एकस्मिन् एतादृशः तत्र समयः आगच्छति कि वयं तत्र त्रुटि न भवेत्। एतादृशः कार्यं नास्ति कि यदि प्रथमं कार्यं भवति, यदि वयं प्रथमं वारं किमपि कार्यं कुर्मः त्रुटि भवति, यदि तदेव कार्यं वयं वारं वारं कुर्मः तो एतादृशः समयः अपि तत्र आगच्छति कि वयं त्रुटिं विना अपि तत्र कार्यं कर्तुं शक्नुमः। कि यथा सः गणेशचन्दे उक्तवान् कि करत् अभ्यास कि सः बहुवारं तत्र दुहा इति श्रुतवान्, अनन्तरम् अभ्यासं कृतवान्, अन्यान् अपि बोधितवान्, अतः सः जानाति कि पूर्वं सः अपि त्रुटिः बहु कृतवान्, अतः भवन्तः तत्र त्रुटयः कृतवन्तः, अनन्तरं तत्र प्रयोगः भवति। पश्यन्तु, यथा मार्जरयोपरि कृतः प्रयोगः, तब थॉर्नडाइक महोदयः आसीत्, अमेरिकादेशीयः एडवर्ड ली थॉर्नडाइक महोदयः, सः मार्जरयोपरि कृतः, तत्र मार्जः आसीत्, मार्जरः भवन्तः म्याऊ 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 बिडाली, तो बिडाल्याः तत् उपरि प्रयोगं कृतवान् अस्माकं थॉर्नडाइक महोदयः। तत्र किं भवति? तत्र पश्यन्तु, एकः तत्र पिञ्जरः अस्ति, एकः तत्र बिडाली भवति, बिडाली किं करोति? तत्र 24 होरात्मक तत्र 24 घंटा पर्यन्तम् एका बिडाली अस्ति, सा बुभुक्षिता भवति। महोदयः ये बुभुक्षितां तस्याः कृते स्थापयति, अनन्तरं सा बहु म्याऊ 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 करोति, भोजनं तत्र न मिलति। अनन्तरं सः तत्र बॉक्स आसीत्, पिञ्जरः, प्रयोगः करोति न थॉर्नडाइक महोदय, तो तत्र बॉक्स आसीत्, पिञ्जरा, अत्र पिपिटि स्क्रीन् उपरि दृश्यते, तो पिञ्जर मध्ये, बॉक्स मध्ये एकः पिञ्जः आसीत्, तो पिञ्जः किं भवति? तत्र द्वारम् उद्घाटितुं यथा पिञ्जः भवति, यथा एतत् पिञ्जः अस्ति, यदि अहं पिञ्जं तत्र स्थापयामः चेत् विद्युत् उद्घाटनं भविष्यति, यथा एवं विद्युत् उद्घाटनम् अभवत्, तथैव पिञ्जर मध्ये एकः तत्र स्विच् आसीत्, तो स्विच् यदि वयं नोदनं कुर्मः चेत् द्वारम् उद्घाटनं भवति, अनन्तरं तत्र बिडाली बहिः आगन्तुं शक्नोति। किन्तु सा तु बिडाली अस्ति, कथं जानाति? यदि मनुष्यः भवति चेत् आहा अत्र गत्वा अहं करोमि, किन्तु सः तत्र बहुवारं किम् इतोपि किम् आसीत्? सः बहु बुभुक्षिता, 24 होरात्मक 24 घंटा 24 घंटा पर्यन्तं भोजनं न दत्तवान् महोदयः। अनन्तरं किं भवति? तस्याः कृते इतोपि किं महोदयः कृतवान्? पश्यन्तु अग्रे, तस्याः एव तत्र रुचि आसीत्, मनोहरं, तत्र जलम् आगच्छति तस्याः मुखे, किं तत्र स्थापयति? मतस्यः प्रियं भोजनं, मतस्य तत्र बिडाल्याः मार्जर्याः प्रियं भोजनम् आसीत्, मतस्यः मीनः मछली प्रियं भोजनं, तो ओहो मम तत्र मतस्या तो बहिः अस्ति, अहम् अन्तः अस्मि, किं करोमि? तद् बॉक्स मध्ये तद् पश्यति, टुकुर् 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 एवमेव पश्यति, किं करोमि, बहु कूर्दनं करोति, अनन्तरं बुभुक्षिता भवति न। यदि वयं बुभुक्षिता भवामः चेत् किं कुर्मः? अत्र गच्छामः, तत्र गच्छामः, अरे माता रोटिका कुत्र अस्ति? रोटिका नास्ति, बिस्कुट् कुत्र अस्ति? मैगी कुत्र अस्ति? किमपि वयं निर्माणं कुर्मः, सर्वं तत्र निर्माणं भवति चेत् वयं खादामः। अब किन्तु बिडाली कथं खादिष्यति? बिडाली तु कुत्र अस्ति? बिडाली कुत्र अस्ति? बॉक्स मध्ये अस्ति, पञ्जरे अस्ति, पिञ्जरा मध्ये अस्ति। अब सः किं करोति? किमपि न कर्तुं शक्नोति, केवल उछलना कूदना एव कर्तुं शक्नोति, एवं अनन्तरं किं भवति? तस्य तत्र समस्या आसीत्, उद्दीपनम् आसीत्। समस्या किमस्ति? उद्दीपनं, बुभुक्षा। उद्दीपनं किमस्ति? बुभुक्षा। उद्दीपक किमस्ति? मत्स्यः, उद्दीपकः अस्ति मछली, मीनः अस्ति। अनन्तरं सः किं करोति? मार्जरी किं करोति? बिडाली किं करोति? बहु उछलना कूदनं तत्रैव करोति। तो अकस्मात्, अचानक अकस्मात् किं भवति? तस्य पादः भवति, मार्जर्याः पादः तत्र स्विच् उपरि
तत्र पिञ्जः उपरि पिञ्जः भवति स्विच् तस्य उपरि एकवारं नोदनं भवति अकस्मात् अचानक एवं स चिन्तनं कृत्वा तत्र न स्थापयति किं कृतवती केवलं तत्र अचानक अकस्मात् तत्र किं भवति तस्य प्रयोगः तस्य पादः स्पर्शः भवति अनन्तरं तत्र ध्वनिः आगच्छति खटाक् अनन्तरं किं भवति द्वारम् उद्घाटनं भवति किं भवति द्वारम् उद्घाटनं भवति अनन्तरं बिडाली आहा अत्र कोऽपि नास्ति तत्र कोऽपि नास्ति पुरतः भोजनमस्ति साक्षात् गच्छति अनन्तरं किं करोति भोजनं करोति अनन्तरं भोजनं किम् अस्ति मत्स्य अस्ति मीना अस्ति तो मत्स्य बहु प्रसिद्धं तत्र अस्ति प्रियं भोजनं अनन्तरं किं करोति सा बिडाली मार्जरी तत्र खादति अनन्तरं थण्डैक् महोदय पश्यति ओहो खादितवती समीचीनम् अनन्तरं तस्याः कृते पुनः स्थापयति कुत्र स्थापयति बाक्स् मध्ये पिञ्जरे पुनः स्थापयति थण्डैक् महोदयः अपि कथमासीत् पुनः स्थापितवान् अनन्तरं पुनः तस्याः प्रियं भोजनं स्थापितवान् अनन्तरं 24 होरात्मकं पुनः बिचारी बिल्ली कथं म्याऊ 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 अरे महोदय एकवारं भोजनं दत्तवान् द्वितीयं वारं पुनः किमर्थं स्थापितवान् सः पुनः प्रयोगः भवति न तो प्रयोगार्थं सः पुनः स्थापितवान् बिडाली कृते भवन्तः अपि प्रयोगं कुर्वन्तु एकं बाक्स् आनयन्तु बिडाली तत्र स्थापयन्तु अनन्तरं तत्र प्रयोगः भविष्यति तो उद्दीपन अनुक्रिया एतस्य सिद्धान्तः सामान्यमस्ति किमपि यत्र तथा नास्ति कि वयं न अवगच्छामः सामान्यः विषयः यथा उद्दीपनं भवति तर्हि उद्दीपनं भवति वातावरणानुसारं यथा तत्र स्वाभाविक भवति अन्तः एव आगच्छति अनन्तरम् उद्दीपकः भवति तत्र कथं भवति वयं निर्माणं कुर्मः उद्दीपकः यथा भोजनम् अस्ति परीक्षा अस्ति यथा मम मनः अस्ति तो मम लेखनं तो लेखनी अस्ति उद्दीपकः यथा वयं कक्षायां गच्छामः तर्हि कक्षायां कोऽपि बालकः बहिः पश्यति चेत् वयं किं कुर्मः पश्यन्तु रसगोलकं तो शीघ्रं तस्य मस्तिष्कः कुत्र आगच्छति कक्षायाम् आगच्छति अनन्तरम् उद्दीपकः तत् प्राप्नोति अनन्तरं तथैव बिडाली आसीत् तो बिडाली किं मार्जरी पुनः बाक्स् मध्ये गता अनन्तरं सः महोदय चिन्तयति किं करोति बिडाली तो बिडाली अरे महोदय बहु तत्र कृतवान् तर्हि बिडाली पुनः कूर्दनं करोति बहु अत्र गच्छति तत्र पिञ्जरे भ्रमणं करोति अनन्तरं पुनः अकस्मात् तत् पिञ्जरे उपरि तस्य पादः गच्छति द्वारम् उद्घाटनं भवति अनन्तरं बिडाली किं करोति तस्य भोजनं करोति अनन्तरं तत्र वारं वारम् एतादृशी प्रक्रिया भवति दोहराना तत्र करोति अस्माकं पुनः पुनः सः एतादृशः प्रयोगः एव महोदयः थण्डैक् महोदयः करोति बिडालीपि अनन्तरम् अवगच्छति कि बहुवारं बहु त्रुटयः सा करोति बिडाली बहु त्रुटयः तत्र करोति अनन्तरं सः अपि अवगच्छति किम् अवगच्छति कि पिञ्जः अस्ति अहं पिञ्जोपरि नोदनं करोमि चेत् किं भविष्यति यदि पिञ्जोपरि अहं नोदनं करोमि चेत् किं भविष्यति कः वदति किं यदि पिञ्जः उपरि तस्य पादः गच्छति किं भवति द्वारम् उद्घाटनं भवति शोभनं अनन्तरं किं भवति कि द्वारम् उद्घाटनं भवति तर्हि सा जानाति यदि अवगच्छति कि वयं वारं वारं जानामि कि चाय निर्माणम् एतादृशं भवति रोट्टिका निर्माणम् एतादृशं भवति शिक्षणम् एतादृशं भवति सम्भाषणम् एतादृशं भवति अनन्तरं वयं त्रुटिं विना पाठितुं शक्नुमः पठितुं शक्नुमः वक्तुं शक्नुमः भाषितुं शक्नुमः अत्र तत् प्रयोगः भवति सामान्यरूपेण अतः बिडाली अपि तत्र अवगच्छति अनन्तरं पश्यन्तु बिडाली पुनः सम्यक् खादति भोजनं पश्यतु तत्र पीपीटी मध्ये तत्र रात्रिकाले एव तत्र दृष्टवान् किमस्ति मछली मीनः कुतः आगच्छति अतः तत्र स्थापितवान् सा खादति पश्यतु रुचिकरं तस्याः भोजनम् अस्ति तत्र म्याऊ म्याऊ इत्यस्य बिडाली मार्जरी तस्याः अस्ति अनन्तरं पश्यन्तु सिद्धान्तस्य वैशिष्ट्यं एतत् किमस्ति प्रमुख आधारः भवति सर्वप्रथमं किं भवति प्रणोदनं ड्रैव् इति यदि अन्तः एव किमपि न आगच्छति तर्हि किं कुर्मः कि प्रणोदनं भवति कि प्रणोदन अनुसारं अस्माकं यथा बुभुक्षा अस्ति तो अन्तः एव स्वाभाविक क्रिया भवति कि अस्माकं किमपि कार्यं करोमि तर्हि कार्यं करणीयं प्रणोदनं
उद्देश्यविहीनाः क्रियाः। वयं पूर्वं किं कुर्मः, उद्देश्यविहीना क्रिया अथवा किम् अस्माकं लक्ष्यम् अस्ति, तो लक्ष्यं वयं प्राप्तुं न शक्नुमः, अनन्तरं तत्र भ्रमणं, यथा बिडाली भ्रमणं करोति, यथा वयं किमपि अध्ययनं कुर्मः, यदि अस्माकं कृते शिक्षा शास्त्री परीक्षा उत्तीर्ण करणीया, एंट्रेंस टेस्ट, यदि वयम् आङ्ग्लविषयं पठामः तर्हि अस्माकं किं भविष्यति, वयम् उत्तीर्ण भविष्यामः। अग्रे आङ्ग्लम् आगच्छति एव न टेस्ट मध्ये, एंट्रेंस मध्ये, तर्हि किं भवति, वयं चिरन्तनीं पठामः, तत्र शिक्षणं पठामः, अनन्तरं तत्र किमपि हिन्दी पठामः, संस्कृतं पठामः चेत् तत्र वयम् उद्देश्य अनुसारं तत् क्रियां कुर्मः, किन्तु उद्देश्यविहीना क्रियाः तत्र न भवति। यदि वयं कुर्मः चेत् तत्र लक्ष्यम् आकस्मिक सफलता, आकस्मिकता तत्र सफलता अस्माकं कृते मिलति। यथा बिडाली प्राप्तवती, तो बिडाली किं पूर्वं तु प्रलोदनम्, अनन्तरं सा उद्देश्यविहीना क्रियाः कृता, कथं प्रयोगः, अनन्तरं किं भवति, उचितायाः प्रतिक्रियानुचयनम्। ये बिडाली ज्ञातवती कि कथं किं करणीयम्, अहं किं करोमि। यदि वयम् अवगच्छामः कि एषः मार्गः मम गृहं प्रति गच्छति, एषः मार्गः नगरं प्रति, यदि वयं गृहं गच्छामः और तद् एतादृशमार्गं तत्र अनेन मार्गेण गच्छामः चेत् वयं न प्राप्तुं शक्नुमः गृहम्, अतः वारं वारं यदि अत्र गच्छामः चेत् वयम् अवगच्छामः एषः मार्गः गृहं प्रति न गच्छति, एषः मार्गः अस्ति, अर्थात् उचित प्रतिक्रिया वयं चयनं कुर्मः। कि अत्र पिञ्जः अस्ति, अहं तत्र स्विच ऑन करोमि, तर्हि उद्घाटनं करोमि, किं भविष्यति, अस्माकं तत्र विद्युत् उद्घाटनं भविष्यति। अहं सम्यक् पठामि चेत् उत्तीर्ण भविष्यामि, शयनं करोमि, वाट्सएप चलामि, फेसबुक चालयामि चेत् न भविष्यामि। अनन्तरं व्यर्थानां प्रतिक्रियाणां निष्कासनम्। देखो, व्यर्थानां प्रतिक्रियाणां निष्कासनम्, अस्य अर्थः कः कि वयं प्रयासं कुर्मः, व्यर्थ क्रियां न कुर्मः। यथा बिडाली आसीत् बॉक्स मध्ये, तो एवम् उछलना एवं कूदना न करोति, अनन्तरं साक्षात् गच्छति, हा ठण्डै महोदय, अरे अहं तो जानामि, अधुना आनयतु, साक्षात् स्विच तत्र पिञ्जः नोदनं करोति, गच्छति, भोजनं करोति। अतः यः बालकः भवति, छात्रः सम्यक् पठति, सः अपि साक्षात् तस्य एवं न करणीयं कि अहं किं करोमि, चिरन्तनी पठामि, किं पठामि, साक्षात् किं भवति, सन्धि पठनीयं, सन्धि पुस्तकं स्वीकरोमि, पठामि। चिरन्तनी यदि पश्यामः चेत् सम्पूर्णं पुस्तकं पृष्ठ वयं पलटना कुर्मः चेत् किमपि लाभः न। सामान्य सन्धि पुस्तकं पठामः, सन्धि अवगतवान्, अतः तत्र व्यर्थ प्रतिक्रियां वयं न कुर्मः। अनन्तरम् अभीष्टानां प्रतिक्रियाणां स्थायीकरणं किमपि स्थायीकरणं, तत् स्थायित्वं सम्यक् भवति। अभीष्टानां यानी कि याः क्रियाः सम्यक् भवन्ति, स्थायी भवति, अस्माकं लक्ष्यं प्रति नयति, तत्र वयं वारं वारं कुर्मः। अनन्तरं धन्यवादः, अस्माकं समयः अपि जातः। अनन्तरं पश्यन्तु कि अत्र अस्माकं लक्ष्यं किमासीत्, पुनः भवताम् उपस्थितिः भविष्यति, अथवा भवन्तः न गच्छन्तु, एकवारम् उपस्थितिम् अपि तत्र स्वीकरोमि। किमस्ति, कदा पर्यन्तं न, अधुना तो इतोपि अस्ति न समयः, 11:15 तः 10:15 तः 11:15 पर्यन्तम् अस्ति न। अस्तु, धन्यवादः, इतोपि समयः अस्ति अस्माकं कृते, अस्माकं चर्चा इतोपि वर्धनं भविष्यति। पश्यन्तु, सिद्धान्तस्य वैशिष्ट्यं भवन्तः अवगतवन्तः। अनन्तरं किं भवति, अनन्तरम् इतोपि एकः तत्र विषयः भवति, इतोपि किम्, अस्य सिद्धान्तस्य मुख्य नियमः इतोपि अस्ति, किन्तु ततः पूर्वम् एकवारं प्रश्नं तत्र यदि भवतां प्रश्नाः सन्ति चेत् भवन्तः प्रष्टुं शक्नुवन्ति, कुत्र भवन्तः न अवगतवान्। यदि किं कोऽपि यदि प्रश्नं करोति कि एल् थोण्डाइक् महोदयः अस्ति, तस्य सिद्धान्तः कः आसीत्, सः कथं प्रयोगं कृतवान्, अस्माकं कक्षायां प्रयोगः कथं भवति, तो भवन्तः पश्यन्तु, अत्र वयं कक्षायां प्रयोगः कथं कर्तुं शक्नुमः। यथा वयं शिक्षाशास्त्रीं कुर्मः, अनन्तरं तत्र पाठितुं गच्छामः, यथा भवतां द्वितीयवर्षे शिक्षणं तत्र टीचिंग प्रैक्टिस इति भविष्यति। अनन्तरं भवन्तः कथं तत्र एतस्य सिद्धान्तस्य प्रयोगं कथं करिष्यन्ति। उद्दीपक अनुक्रिया मुख्यम् अस्ति,
प्रमुख्यमस्ति कि वयं कक्षायां गच्छामः, कक्षायां गत्वा कि बहुवारं किं भवति, अनेके छात्राः ध्यानं न ददति। अतः वयं किं कुर्मः, किमपि उद्दीपकं स्वीकुर्मः। यथा ऑफलाइन कक्षा अस्ति, ऑफलाइन कक्षायाम् उद्दीपकः कः भवितुं शक्नोति, वयं यथा मोबाइल अस्ति अथवा कस्यापि समीपे यदि लैपटॉप भवति अथवा लैपटॉप तो इतोपि न भवति, तत्र सारणीं भवति, सूची भवति, पोस्टर निर्माणं भवति, सर्वम् उद्दीपक मध्ये आगच्छति। किमपि तत्र वयं स्वीकुर्मः कि भिन्नरूपेण किमपि अस्माकं समीपे आसीत् भवत्, तत्र भवेत् चेत् सम्यक् भवेत्। यथा अहं प्रतिदिनं तत्र एवमेव प्रकारेण पाठयामि। यदि अहम् एकस्मिन् दिने दूरवाण्यां किं करोमि, एकं चित्रं प्रदर्शयामि, चलचित्रं प्रदर्शयामि, तो तत्र सम्यक् भविष्यति, तेषां तत्रापि उद्दीपकः तत्र भवति। अनन्तरम् अत्र कस्यापि प्रश्नः अस्ति चेत् भवन्तः प्रष्टुं शक्नुवन्ति। इतोपि एकः सामान्यः विषयः अस्ति, तस्य उपरि एकं चर्चां कुर्मः। कस्यापि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति। कुत्र न अवगतवान् अथवा कथं प्रयोगः करणीयम्, इतोपि उदाहरणानि कानि भवितुं शक्नुवन्ति। किं भवति, एतादृशः किमपि नास्ति चेत् भवन्तः केवलम् उपस्थितिं नेतुम् आगतवन्तः न, तत्र अवगन्तुम् आगतवन्तः। अतः भवन्तः अपि अत्र वक्तुं शक्नुवन्ति, कथं तत्र भवन्तः अवगतवान् इति अपि वक्तुं शक्नुवन्ति, कथं प्रयोगः भवति। कः प्रश्नः, कस्य प्रश्नः अस्ति, कोऽपि प्रष्टुम् इच्छति वा? सिन्धे जी महोदय, भवान् उक्तवान् उद्दीपकस्य आवश्यकता भवति, यथा किमपि कार्यकरणाय उद्दीपनं केवलम् उद्दीपनेन कार्यं न भवति, किं भवति, उद्दीपकः आवश्यकः एव। न एतादृशः नास्ति, किन्तु किं भवति, प्रायः उद्दीपक अनुसारम् एव वयम् अनुक्रियां कुर्मः। यथा लघुबालकः भवति, सः रोदनं करोति। किमर्थं रोदनं करोति? उद्दीपनं किमस्ति, बुभुक्षा अस्ति, अतः रोदनं करोति। दुग्धं किमस्ति, उद्दीपक अस्ति, सः उद्दीपकं प्राप्नोति, अनुक्रियां करोति, अनन्तरं तस्य भवति। अनन्तरं किमस्ति, उद्दीपन बिना किं न, उद्दीपक बिना अनुक्रिया। यथा उद्दीपनं तु वै भवति एव, उद्दीपक बिना अनुक्रिया भवितुं शक्नोति। एतादृशमपि नास्ति यदि उद्दीपकः नास्ति। किमस्ति के थोण्डैक् महोदयः अस्ति, तो थोण्डैक् महोदयस्य तस्य सिद्धान्तस्य किमस्ति, सः पुरस्कार उपरि बलं ददाति। यदि छात्रस्य कृते पुरस्कारः मेलिष्यति चेत् तस्य कृते लाभः भविष्यति, एवं पुरस्कारम् अनुसृत्य सः कार्यं करिष्यति। यदि तस्य कृते पुरस्कारः मेलिष्यति चेत् तस्य इतोपि वर्धनं भविष्यति, बुद्धि तो न, केवलं तत्र इतोपि अधिकं कार्यं करिष्यति सः। यथा भवन्तः यदि वयं गीतं गायामः अस्माकं संस्थाने, तर्हि अस्माकं कृते प्रमाणपत्रं मिलति चेत् वयं किं कुर्मः, अरे वा, अत्र तु प्रमाणपत्रं मिलति, उपहारं मिलति, धनमपि कदाचित् ददति, तत्र मिलति। अनन्तरं किं कुर्मः, वयं द्वितीयं वारमपि प्रयासं कुर्मः, गीतगायनस्य, भाषणं दद्मः, नृत्यं कुर्मः, नाटकं कुर्मः। तत्र किं भवति, उद्दीपकः तत्र भवति। किन्तु एतादृशमपि नास्ति, कोऽपि अनेके छात्राः भवन्ति, अनेके जनाः भवन्ति, ते उद्दीपक बिना अपि अनुक्रियां कुर्वन्ति। एतादृशाः जनाः अपि भवन्ति। एवं नास्ति कि उद्दीपकः एव आवश्यकः अस्ति, किन्तु अस्मिन् सिद्धान्ते उद्दीपकस्य बहु महत्त्वम् अस्ति। यदि किम् अस्ति कि उद्दीपकं यदि वयं कक्षायां स्वीकुर्मः, पाठन अवसरे, पाठन समये यदि वयम् उद्दीपकं स्वीकुर्मः चेत् अस्माकं कक्षायां सम्यक् भवति। यदि अत्रैव पश्यतु, यथा अहं भवतां कृते अभ्यासं कारयामि, पाठयामि वा, तर्हि तत्र उद्दीपके किम् अस्ति, PPT अस्ति, हावभाव शैली अस्ति। यदि अहं सामान्यरूपेण अत्र आगच्छामि, केवलं हस्तं कोशे स्थापयामि,
अनन्तरं पाठयामि वदामि किं भवति भवन्तः श्रवणं कुर्वन्ति न श्रवणं कुर्वन्ति अत्र पीपीटी इति अस्ति चेत् भवन्तः किं कुर्वन्ति तत्र पश्यन्ति हा ओहो मार्जरी एतादृशी अस्ति बॉक्स एतादृश अस्ति अत्र किं भवति उद्दीपक भवति उद्दीपक तत्र अनुसारेण किं एतत् पीपीटी भवतां कृते उद्दीपकः अस्ति भवतां कृते किमस्ति उद्दीपकः अस्ति यदि वयं कार्यक्रमे गच्छामः तो कार्यक्रम अस्माकं तत्र उद्दीपकं चायम् इत्यादि किं भवति उद्दीपक ओहो तत्र चायं मेलिष्यति अतः अहं कार्यक्रमे गच्छामि मिष्टान्नं मेलिष्यति अतः गच्छामि सिन्धे जी अवगतवान् इदानीं किं भवतः उद्दीपकः पीपीटी वा अथवा वयं मम उद्दीपकः भवन्तः सर्वे छात्राः मम उद्दीपकः छात्राः पीपीटी तो भवतां कृते उद्दीपक अस्ति पीपीटी भवतां कृते कथं हाँ चिन्तयतु भवतां कृते कथं हि अनेके शिक्षकाः भवतां समेषां कृते पाठयन्ति अनन्तरं भवन्तः किं कुर्वन्ति कि दूरवाणी स्थापयति अनन्तरं चायं पिबन्ति अनन्तरम् अथवा भोजनं कुर्वन्ति अथवा यानं चालयन्ति किन्तु यदि भवन्तः अत्र पश्यन्ति पीपीटी दृश्यते चेत् भवन्तः ओहो पीपीटी अस्ति सामान्य तत्र सम्यक्तया तत्र दूरवाणीं पश्यन्ति अतः तत्र उद्दीपकस्य प्रभावः भवति यथा भवन्तः कक्षायां गच्छन्ति पाठयितुं जैसे शिक्षाशास्त्री द्वितीयवर्ष में भवन्तः तत्र गच्छन्ति द्वितीयवर्षे तर्हि भवन्तः वदिष्यन्ति रसगोलकं यदि हस्ते नास्ति तथापि उद्दीपकाः एतादृशमपि नास्ति कि वयं हाव भाव हाँ तथैव कि उद्दीपक एतादृशापि न भवति कि अहं किमपि स्थापयामः किमपि स्वीकुर्मः एव अनन्तरं किं भवति कि सामान्यरूपेण अपि तत्र प्रयोगः भवितुं शक्नोति अस्माकं वाचिक वदामः तथापि रसगोलकं तो छात्र जो भी होंगे जो छात्राः भवन्ति पश्यन्ति ओहो दीपक जी गुरुजी अस्ति किम् उक्तवान् रसगोलकं महोदय गुरुजी रसगोलकं कुत्र अस्ति रसगोलकं हस्ते नास्ति ओहो अरे गुरुजी मम तो ध्यानम् आसीत् कि अहं तत्र मैगी खादामि पिज्जा खादामि अत्र रसगोलकम् अपि न मिलति चेत् तस्य किं भवति मनः अत्र आगच्छति शरीरः तु कक्षायां भवति कदाचित् मनः यदि न भवति चेत् कक्षायाम् आगच्छति अतः उद्दीपक अनुक्रिया तत्र उद्दीपकः बहु भवति अनुक्रियां कर्तुं पूर्वं तो उद्दीपनं भवति उद्दीपनं तो अस्माकं जीवने भवति एव तो गणेशचन्दे महोदयस्य प्रश्नः गणेशस्य प्रश्नः आसीत् कि उद्दीपक विना कार्यं भवितुं शक्नोति आम् किन्तु उद्दीपनं तु भवति एव जीवने उद्दीपनं विना तु कार्यम् एव न चलिष्यति यथा वृत्ति अस्माकं किमर्थे वृत्ति कृते वयम् अध्ययनं कुर्मः यदि अध्ययनं सम्यक् भविष्यति चेत् वृत्ति धनमपि उद्दीपकः एव अस्ति तथा अत्र प्रयोगः भवति इतोपि कस्यापि प्रश्नः उदाहरणं लभ्यते वा अस्य उद्दीपकं विना कार्यं यत्र कुर्मः वयं किम् उद्दीपकं विना यत्र वयं कार्यं कुर्मः तस्य उदाहरणं सम्भवति वा यथा किं सम्भवः भवति अच्छा उदाहरणं हाँ पश्यन्तु न यथा अनेके स्वयंसेवकाः भवन्ति स्वयंसेवकाः तत्र देखिए अब स्वयंसेवक इतना ही कहने से आपके मन में वह आ गया होगा मुझे आगे कहने की उतनी आवश्यकता नहीं पड़ेगी यदि सभी के लिए समझाने के कहें तो आप इसमें समझ सकते हैं इतने स्वयंसेवकाः भवन्ति तेषां कृते उद्दीपकः तथा न भवति कि राष्ट्र सेवां ते कथं कुर्वन्ति अन्येषां कार्यं कुर्वन्ति यथा स्वस्य उदाहरणमेव ददामि मम उदाहरणमेव अस्ति यथा अहं सम्भाषणं पाठयामि सरल संस्कृत सम्भाषणम् अस्ति अहं पाठयामि मम कृते धनं न मिलति अहं धनं न स्वीकरोमि न मिलति तो न वदामि न स्वीकरोमि इति अस्ति अहं धनं न स्वीकरोमि धनं किमस्ति उद्दीपकः अस्ति तो वयं अहं धनं न स्वीकरोमि तत्र किमस्ति उद्दीपक विना अनुक्रिया अस्माकं कृते भवति तथा इतोपि न किमस्ति चिन्तने मुख्य किं भवतां किम् आसीत् किं चिन्तनं
कि चिन्तनम् एव प्रमुख्यं भवति। समेषां चिन्तनम् एकमपि चिन्तनं न भवितुं शक्नोति, अतः समेषां चिन्तनं भिन्नं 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 भवति। आम् आम् भिन्नं भवति। अत्र चिन्तनस्य कार्यं भवति, एतत् तथा न भवति कि और इतोपि एवं नास्ति कि एकस्य उद्दीपनस्य एकम् एव उद्दीपकं भवेत्। एक ही उद्दीपन का एक ही उद्दीपक हो एतादृशमपि तत्र नास्ति। सामान्य रूपेण तत्र किमस्ति कि अनेके उद्दीपकाः भवितुं शक्नुवन्ति। यथा अहं यदि अध्ययनं करोमि चेत् किं मेलिष्यति? परीक्षा परिणाम सम्यक् भविष्यति, अग्रे वृत्तिः मेलिष्यति, धनं मेलिष्यति, मम परिवारः प्रसन्नः भविष्यति। एकस्यां कक्षायां छात्राध्यापकयोः मध्ये कः उद्दीपकः, कः उद्दीपनं, किम् उद्दीपनं? कक्षायां छात्राध्यापक मध्ये यथा वयं भवन्तः कक्षायां गच्छन्ति तत्र व्हाइट बोर्ड अथवा ब्लैक बोर्ड इति भवति। छात्राणां कृते भवन्तः यदि एकः छात्रः न स्वीकरोति, यदि भवान् दीपक अस्ति तो दीपक ब्लैक बोर्ड नीत्वा गच्छति, तत्र एवं स्थापयति पृष्ठे, अनन्तरं छात्रं वदति कि भवान् जानाति रसगोलकं कथं भवति, बिडाली कथं भवति, तो सह न अवगच्छति। यदि दीपक जी ने क्या बनाया, यदि बिल्ली का चित्र बना दिया, बिडाली बना दी, या फिर बिल्ली, या फिर बाजार से आप ले आए, आपड़ से उसको बिल्ली को लाए, तो वो क्या हो गया? बच्चों के लिए उद्दीपक हो गया। छात्र अध्यापक के लिए क्या वो हो गया? उद्दीपक। तो उसमें क्या हो जाता है? और छात्र अध्यापक के लिए उद्दीपक क्या हो जाता है? यदि हमको देखो छात्रों के लिए उद्दीपक तो वो हो जाएगा, किं भविष्यति? तत्र छात्राणां कृते उद्दीपकः ब्लैक बोर्ड अथवा बिडाली अस्ति, किन्तु यदि छात्राध्यापकस्य कृते उद्दीपकं वयं पश्यामः चेत् शिक्षकस्य प्रतिपुष्टि एव बहु महत्वपूर्णम् उद्दीपकं वर्तते। कथं? तत्र यदि वयं समीचीनतया वयं पाठयामः चेत् अस्माकं शिक्षकः अस्माकं कृते सम्यक् भविष्यति, उत्तमम् इति तत्र लेखनं करिष्यति, अस्माकं कृते पाठयोजना सम्यक् करिष्यति चेत् अस्माकं कृते उद्दीपक सः अस्ति। अस्माकं कृते तत्र छात्राध्यापकस्य कृते तत्र पाठनं तु भवति एव, छात्राः तु भवन्ति एव, किन्तु तस्मिन् सन्दर्भे तस्मिन् स्तरे सः एव तत्र उद्दीपकः भवति। इतोपि अस्तु, हाँ, इतोपि किं भवति कि थोण्डैक् महोदयस्य किमस्ति, मुख्यनियमाः इतोपि गौणनियमाः वर्तन्ते। किमस्ति? मुख्यनियमाः एवं गौणनियमाः। तो मुख्यनियमाः यथा अस्ति, प्रथमः अस्ति तत्परतायाः नियमः, द्वितीयः अस्ति अभ्यासस्य नियमः, तृतीयः अस्ति प्रभावस्य नियमः। तत्र मुख्यनियमः अस्ति। तत्र तत्परतायाः नियमे किम् आगच्छति? अस्माकं तत्र वयं किमपि कार्यं कुर्मः, तो कार्ये यदि अस्माकं तत्परता भवति, अस्माकं किमपि वयं तत्र किमपि कार्यं कुर्मः, यदि अस्माकं कृते यथा अहम् अत्र अभ्यासं कारयामि, मम तत्परता किमपि आसीत् कि अहं PPT निर्माणं करोमि, किमपि लेखं तत्र लिखामि, अनन्तरं कक्षायां गत्वा पाठयामि, किं भवति? तत्परता भवति। यथा बिडाली आसीत्, तो बिडाल्याः तत्र बुभुक्षा आसीत्, अतः बुभुक्षा, अनन्तरं तस्य कृते बहु प्रयत्नं तत्र करोति, तत्परता मध्ये तत्र भवति। अनन्तरम् अस्ति अभ्यासस्य नियमाः सन्ति। अभ्यासस्य नियमः कि अभ्यासस्य इतोपि भिन्नं प्रकारेण तत्र वर्तते। तो अभ्यासस्य नियमे किं भवति कि बिडाली बहुवारम् अभ्यासं करोति, तथैव वयं जीवनेऽपि बहुवारम् अभ्यासं कुर्मः चेत् अस्माकं कृते तत्र लाभः भवति। किन्तु थोण्डैक् महोदयस्य अभ्यासस्य नियमः किं कि बहु वारं एकाम् एव अनुक्रियां कुर्मः चेत् सफलता मेलिष्यति। अतः केचन विद्वांसः अस्य सिद्धान्तस्य कृते सम्यक् अपि न वदन्ति, किन्तु सामान्यप्रकारेण तत्र सम्यक् अस्ति। अनन्तरम् इतोपि प्रभावस्य नियमः। प्रभावस्य नियमे किं भवति? अत्र तो किमस्ति कि प्रभाव मध्ये कि पूर्वं तु शिक्षकस्य प्रभावः कथमस्ति, अनन्तरं छात्रस्य प्रभावः कथमस्ति। कि प्रभाव विषये कि शिक्षकः कथं पाठयति, केन माध्यमेन
पाठयति अत्र प्रयोगः अतः भवति कि शिक्षकः पाठयति अनन्तरं छात्रः कथं तत्र अवगच्छति छात्रस्य अपि प्रभावः भवति अनन्तरम् अस्माकं या सामग्री वर्तते तो सामग्री अनुसारेण अपि वयं कार्यं कर्तुं शक्नुमः अत्र गौणनियमेषु इतोपि पञ्च देखो सामान्य मुख्यनियमाः त्रयः मुख्यनियमाः वर्तन्ते अनन्तरं पञ्च गौणनियमाः सन्ति यथा बहुप्रतिक्रियानियमः प्रथमः बहुप्रतिक्रियानियमः तो अत्र तो सामान्यरूपेण ज्ञायते बहुवारं प्रतिक्रियां कुर्मः वयम् अनन्तरमस्ति विन्यास्य अभिवृत्तेर्नियमः यदि वयं किमपि तत्र कार्यं कुर्मः यदि तत्र विच्छेदं कुर्मः अत्र एतत् कार्यम् अनेन प्रकारेण भविष्यति एतत् कार्यम् अनेन प्रकारेण भविष्यति यथा वयं दिनचर्यानिर्माणं कुर्मः अस्मिन् समये एवं कुर्मः अस्मिन् समये एवं कुर्मः तर्हि अत्र कार्यं भवति अनन्तरमस्ति तत्त्वानां प्राबल्यस्य नियमः तत्र वयं किमपि अनन्तरं किं कार्यं कथं करणीयं केन प्रकारेण करणीयं वयं किमपि आनयामः यथा निबन्धः लेखनीयः तो निबन्धः लेखनीयः लेखनी आवश्यकं लेखनी आवश्यकी अस्ति अनन्तरं किमपि तत्र संक्षेपेण वयं नेट् माध्यमेन पश्यामः कथं लेखनीयं करणीयं तत्र वयं चिन्तनं कुर्मः अनन्तरम् उपकरणानि वयं योजयामः अनन्तरम् अस्ति सादृश्यानुक्रियानियमः नियम तथा कथमस्ति एतस्य नियमः सादृश्यानुक्रिया कि क्रियाः भिन्नरूपेण तत्र न भवेत् समानक्रियाः यदि भवन्ति कि वयम् एकं कार्यं भिन्न तत्र गति भिन्न रीत्या कुर्मः चेत् तत्र किमपि परिणामः अपि भिन्नः भवेत् किन्तु वयं यदि प्रयासम् एकस्मिन् तत्र एकस्यां दिशौ तत्र दिशामध्ये कुर्मः चेत् किं भविष्यति तत्र सम्यक् भविष्यति अनन्तरमस्ति साहचर्यात्मक स्थानान्तरणं कि वयम् एकं वारं प्रयोगं कुर्मः तो सः एव प्रयोगः वयं द्वितीये परिस्थितिमध्ये यदि प्रयोगं कुर्मः चेत् अस्माकं कृते अत्र लाभः भविष्यति यथा किमस्ति यथा गणितस्य छात्रः अस्ति गणितविषयस्य छात्रः अस्ति सः वारं एकं तत्र सवाल इति भवति तत्र प्रश्नः भवति तो प्रश्नस्य उत्तरं सः हल् करोति यथा 2 अस्ति 2 धन 2 अस्ति चेत् किं तत्र षट् आगच्छति किन्तु सः बहुवारं तत्र करोति अनन्तरं तस्य किं भवति त्रुटयः भवन्ति त्रुटिमाध्यमेन अनन्तरं सः वारं एवं करोति तो सः तत्र आगच्छति किं 2 अस्ति अनन्तरं पुनः 2 अस्ति अनन्तरं पुनः 2 अस्ति तो एवं यदि लघु बालकः भवति सः 2 दण्डी एवं तत्र खींचना इति करोति अतः किं भवति 1 2 1 2 1 2 तर्हि 2 2 2 तत्र षट् इति आगच्छति अनन्तरं किं भवति कि वयं त्रुटि कुर्मः तो त्रुटि यथा कः आविष्कारमध्ये यथा पूर्वम् एव उक्तवान् तथा बल्ब तत्र विद्युद्दीपस्य आविष्कारः वयं चिन्तितवन्तः वयं तत् अनन्तरम् अस्ति कार्यस्य सम्पादने तत्र छात्राणां कृते यदि वयं स्वतन्त्रतां दद्मः छात्राणां कृते स्वतन्त्रता देया यदि छात्राणां कृते स्वतन्त्रता वयं न दद्मः चेत् किं भविष्यति ते कार्यम् एव न करिष्यन्ति त्रुटिम् एव न करिष्यन्ति तर्हि अत्र किम् अस्ति इतोपि तत्र अधिगमः यः अस्ति कि अधिगमः अस्माकं तत्र विषयः तथा आसीत् कि अधिगमः तत्र वयं वदामः कि अधिगम सिद्धान्तः अस्ति तो यदा थोण्डैक् महोदयः अस्ति तो अधिगम सिद्धान्तस्य जनकः अपि थोण्डैक् महोदयः एव अस्ति अस्तु तर्हि उद्दीपन अनुक्रिया संदर्भे भवन्तः पठितवन्तः अनन्तरम् इतोपि एकं वारं पश्यन्तु अस्य नामानि यथा सम्बन्धसिद्धान्तः संयोजनवादः प्रयत्न त्रुटि सिद्धान्तः सामान्यरूपेण इतोपि एकवारम् अवगच्छामः किं किं पठितवन्तः सम्बन्धसिद्धान्तः संयोजनवाद अत्र अनन्तरं प्रयत्न त्रुटि सिद्धान्तः तथा नामानि सन्ति तत्र परीक्षायामपि सम्बन्धसिद्धान्तविषये लिखन्तु संयोजनवाद विषये लिखन्तु प्रयत्न त्रुटि सिद्धान्तविषये लिखन्तु अतः तत् प्रयोगः भवन्ति अनन्तरं सामान्यपरिचयः भवन्तः अवगतवन्तः
अनन्तरं तथैव उद्दीपनम् अनुक्रियामपि ज्ञातवन्तः। मध्ये उद्दीपकपि आगच्छति, उद्दीपक विनापि कार्यं भवितुं शक्नोति इति प्रथमा पङ्क्तिः अपि तथैव वदति। अनन्तरं महोदयः किं कृतवान्, कार्यं कृतवान्, प्रयोगं कृतवान्, तो बाक्स् मध्ये तत्र निर्माणं कृतवान्। तो अत्रापि भवन्तः अवगतवन्तः सिद्धान्तस्य वैशिष्ट्यं। तो वैशिष्ट्यं तदेव अस्ति, यदा बिडाली कथं कार्यं कृतवती, वयं कथं कार्यं कुर्मः, कक्षायां वयं कथं प्रयोगं कर्तुं शक्नुमः, अस्य तत्र सिद्धान्तस्य वैशिष्ट्यम् इति अस्ति। अनन्तरम् अस्तु, तर्हि अत्र पर्यन्तम् एव वयं पठामः। अग्रिमकालांशे चर्चां कुर्मः। सर्वेभ्यः धन्यवादः। एकं वारम् उपस्थितिम् इतोपि स्वीकरोमि, के सन्ति इति एकवारं वदन्तु। हाँ, अत्र तु 28 नास्ति। हाँ, तो 29 तो अस्ति, 29, 30, 31, अस्मि महोदय। 32, अस्मि महोदय। 33, उपस्थितोऽस्मि। 34, अस्मि आचार्य। 35, अस्मि आचार्य। 36 नास्ति, 37, 37 नास्ति। हाँ, अस्ति 38, 39 नास्ति, 40, 41 नास्ति। प्रातःकाले तो यदा योजनं जाता तदा तो आसीत्, अधुना नास्ति। 42 अधुनापि नास्ति। 43 नास्ति। 44 उपस्थितोऽस्मि अहं। 43 अस्ति भवान्। अस्मि महोदय। 44 हाँ, अस्मि महोदय। 45 अस्मि महोदय। अस्मि। हाँ, 46 अस्मि महोदय। 47 अस्ति वा? नास्ति। 48 अस्मि महोदय। 49 अस्मि महोदय। हाँ, 50 आं महोदय अस्मि। 51 अस्मि महोदय। 52 आं महोदय। 53 54 हाँ, तो प्रारंभे हाँ 52 आम्, 43 अच्छा 53 अस्ति। इतोपि 49 हाँ अस्ति। अस्तु, तर्हि इतोपि भवतां अभवत् किम्? हाँ 43 अभवत्। आमाम् अवत्। अस्तु अस्तु। हाँ, तर्हि धन्यवादः भवतां समेषाम्। इतोपि अहं अस्माकं गुरुजी अस्ति, गुरुजी किमपि निर्देशः दास्यति, अनन्तरं वयं चलामः। गुरुजी। महोदय 41 बहु धन्यवादः शिवं महोदय। बहु सम्यक् पाठितवान्। अनन्तरम् उदाहरणे साकम् अनन्तरं PPT निर्माणं कृत्वा बहु सम्यक् पाठितवान्। बहु समीचीनम् आसीत्। वर्धापनानि बहु समीचीनं। तर्हि नमो नमः। नमो नमः। अस्तु, सर्वेभ्यः नमः। लेप्टाप् भवितुं शक्नुवन्ति। अस्तु, सर्वेभ्यः नमः, धन्यवादः। सर्वेषां कृते प्रेषयतु। आमां भवान् एतत् कृतवान्, सर्वेषां कृते प्रेषयति चेत् सर्वेपि एकवारं द्रष्टुं शक्नुवन्ति, अनन्तरं पठितुमपि शक्नुवन्ति। आम्, यदा गुरुजी
भवन्तं प्रेषितवान्, भवान् ग्रुप् मध्ये प्रेषयतु शिक्षाशास्त्री प्रथम वर्षस्य। अस्तु अस्तु जी गुरुजी। नमो नमः सर्वेभ्यः नमः सर्वेभ्यः नमः। अस्तु गुरुजी, नमो नमः, नमो नमः, नमो नमः। नमो नमः।